है क्या वो? Yes. Hare Krishna. We are learning Prahlada Stuti from Srimad Bhagavatam, 7th canto, 9th chapter. Yesterday, last class, we learned the 20th text in the prose mode. Today, we will learn in the tune. All of you repeat after me. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Yasmin yato yarhi yena cha yasya yasmad. Yasmin yeto yena yasmad. Yasmin yato yarhi yena cha yasya yasmad. Yasmin yeto yena yasmad. Yasmai yatha yad utayasva paraparo va. Yasmai yada yasmad. Yasmai yatha yad utayasva paraparo va. Yasmai yada yasmad. Bhava karoti vikaroti prathak svabhavah. Bhava karoti vikaroti prathak svabhavah. Sanchoditastadakilam bhavata swarupam. Sanchoditastadakilam bhavata swarupam. दो लाइन. यस्मिन् यतो यर्हि येन च यस्य यस्माद् यस्मै यथा यदुत यस्त्वपरः परो वा. Yasmai yeto यस्मिन् यतो यर्हि येन च यस्य यस्माद् यस्मै यथा यदुत यस्त्वपरः परो वा. Yasmin yeto भावः करोति विकरोति पृथक् स्वभावः. संचोदितस्तदखिलं भवतः स्वरूपम्. सर्वरूपम्. भावः करोति विकरोति पृथक् स्वभावः. संचोदितस्तदखिलं भवतः स्वरूपम्. पूरा श्लोक अच्छी तरह से सुनकर दोहराना. यस्मिन् यतो यर्हि येन च यस्य यस्माद् यस्मै यथा यदुत यस्त्वपरः परो वा. भावः करोति विकरोति पृथक् स्वभावः. संचोदितस्तदखिलं भवतः स्वरूपम्. Yasmin yato yena yasmad. Yasmin yata yasmada parova. Bhavam karoti prathasvaha. Udita bhavata sarupam.
यस्मिन् यतो यर्हि येन च यस्य यस्माद् यस्मै यथा यदुत यस्त्वपरः परो वा भावः करोति विकरोति पृथक् स्वभावः संचोदितस्तदखिलं भवतः स्वरूपम् यस्मिन् यतो येन च यस्य यस्मात् यस्मै यस्मै यथा यथा परो वा भावः करोति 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 पृथक् स्वभावः संचोदितस्तदखिलं भवतः स्वरूपम्. Verse number 21. Let us learn word by word. Maya, माया Manaha, मनः Srujati, सृजति Karmamayam, कर्ममयम् कर्ममयम् Baliyaha, बलीयः Kalena, कालेन कालेन Choditaguna, चोदितगुण Anumatena, अनुमतेन Pumsaha, पुंसः Chandaha, छन्दः Mayam, मयम् मयम् Yat, यत् Ajaya, अजय अजया Arpita, अर्पित अर्पित Shodasha, षोडश षोडश Aram, अरम् अरम् Samsara Chakram, संसार संसारचक्रम् Aja, अज Kaha, कहा कः Aditaret, अतितरे Twat Anyaha. तत् तदन्यया त्वत् अन्यः. Translation. O Lord, O Supreme Eternal, by expanding your plenary portion, you have created the subtle bodies of the living entities through the agency of your external energy, which is agitated by time. Thus, the mind entraps the living entity in unlimited varieties of desires to be fulfilled by the Vedic directions of Karma Kanda, fruitive activity, and the 16 elements. Who can get free from this entanglement unless he takes shelter of your lotus feet? Beautiful shloka. Let us learn in the prose mode. Maya manasrujati karmamayam baliyaha माया मन सृजति कर्ममयम् बलिया Maya manasrujati karmamayam baliyaha माया मनसृजति कर्ममयं बलीयः Kalena chodita gunanumatena pumsaha कालेन कालेन चोदितगुणानुमतेन पुंसः Kalena chodita gunanumatena pumsaha कालेन कालेन चोदितगुणानुमतेन चोदितगुणानुमतेन पुंसः Chandomayam yad ajayarpita shodasharam छन्दोमयम् चन्द्रोमयं यद् अजयार्पितषोडशम् छन्दोमयं यत् अजयार्पित षोडशारं चण्डोमयम् षोडशारम् संसारचक्रम् अज कोटितरे त्वदन्यः संसारचक्रम् अजकोटितरे त्वदन्यम् संसारचक्रम् अज कोटितरे त्वदन्यः
संसारचक्रम् अजकोटितरेत्वदन्यः मायामनसृजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः मायामनसृजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः छन्दोमयं यद् अजयार्पितषोडशारं संसारचक्रम् अजकोटितरे त्वदन्यः छन्दोमयं यत् अजयार्पितषोडशारं संसारचक्रम् अजकोटितरे त्वदन्यः छन्दोमयं संसारचक्रम् अजकोटितरे त्वदन्यः। पूरा श्लोक मायामनसृजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः छन्दोमयं यत् अजयार्पितषोडशारं संसारचक्रम् अजकोटितरे त्वदन्यः मायामनसृजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः छन्दोमयं यद् संसारचक्रम् अजकोटितरे त्वदन्यः। मायामनसृजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः छन्दोमयं यत् अजयार्पितषोडशारं संसारचक्रम् अजकोटितरे त्वदन्यः मायामनः कर्ममयं बलीयः छन्दोमयं यद् संसारचक्रम् अजकोटितरे त्वदन्यः। मायामनसृजति कर्ममयं बलीयः मायामनसृजति कर्ममयं बलीयः मायामनसृजति कर्ममयः कालेन चोदितगुणानुमतेन पुंसः कालेन चोदितगुणानुमतेन पुंसः कालेन चोदितगुणानुमतेन पुंसः कालेन चोदितगुणानुमतेन पुंसः छन्दोमयं यद् अजयार्पितषोडशारम् छन्दोमयं यद् अजयार्पितषोडशारम् छन्दोमयं यद् अजयार्पितषोडशारम् छन्दोमयं यद् अजयार्पितषोडशारम् संसारचक्रम् अजकोटितरे त्वदन्यः संसारचक्रम् अजकोटितरे त्वदन्यः संसारचक्रम् अजकोटितरे त्वदन्यः संसारचक्रम् अजकोटितरे त्वदन्यः मायामनसृजति कर्ममयं बलीयः
कालेन चोदित गुणानुमतेन पुंसः कामनः कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः मायामनसृजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः मायामनसृजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः छन्दोमयं यत् अजयार्पितषोडशारं संसारचक्रम् अजकोटितरे त्वदन्यः संसारचक्रम् अजकोटितरे छन्दोमयं यत् अजयार्पितषोडशारं संसारचक्रम् अजकोटितरे त्वदन्यः छन्दोमयम् अजयार्पितषोडशरम् संसारचक्रम् अजकोटितरे तदन्यः मायामनसृजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः छन्दोमयं यत् अजयार्पितषोडशारं संसारचक्रम् अजकोटितरे त्वदन्यः मायामनसृजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः छन्दोमयम् अजयार्पितषोडशरं संसारचक्रम् अजकोटितरे तदन्यः मायामनसृजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः छन्दोमयं यत् अजयार्पितषोडशारं संसारचक्रम् अजकोटितरे त्वदन्यः मायामनसृजति कर्ममयं बलीयः येन चोदितगुणानुमतेन पुंसः छन्दोमयं यद्भजयार्पितषोडशरं संसारचक्रम् अजकोटितरे तदन्यः। आज सीखा हुआ श्लोक एक बार पारायण होगा मेरे से 20 and 21। अभी क्लास खत्म नहीं हुआ, प्लीज बात हरे मत कृष्ण करो। माताजी ನಂದನಂದಾಷ್ಟಕನಾ ಸುಚಾರು ವಕ್ರಮಂಡಲಂ ಸುಕರ್ಣರತ್ನ ಕುಂಡಲಂ और मेरा खत्म नहीं हुआ क्लास, ये क्या चालू है? ನಮಾಮಿ प्लीज प्लीज आई व्हाट हैपेंड? अभी क्लास खत्म नहीं हुआ है, ललिता माताजी म्यूट ಮಾಡ್ಕೊಳ್ಳಿ। रिकॉर्डिंग चालू है। टेक्स्ट 20 यस्मिन् यतो यर्हि येन च यस्य यस्मात् यस्मै यथा यद् उत यस्त्वपरपरो वा भावः करोति विकरोति पृथक् स्वभावः संचोदितस्तदखिलं भवतः स्वरूपम्। 21st श्लोक। मायामनसृजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः छन्दोमयं यत् अजयार्पितषोडशारं संसारचक्रम् अजकोटितरे त्वदन्यः। All of you repeat after me. Hare Krishna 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 Hare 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 कृष्ण हरे कृष्ण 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 Hare हरे Hare हरे।
हरे राम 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 हरे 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 राम हरे राम राम राम